मद्गुरु श्री जगद्गुरु मदात्मा सर्वभूतात्मा तस्मै श्री गुरवे नमः। मुखं करोति वाचालं पंगुं लंघयते गिरिं यत्कृपातमहं वन्दे परमानंद माधवम्। विद्या संध्यदेवोद्रेकाद् विद्यार्जनीक्षये जदुदेति नमस्तस्मै कस्मैश्चित् विशतस्तुते। श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विश्वविद्यालय से आधुनिक विषय पीठ अंतर्गत अयं शोध विभाग शोध प्रकाशन विभाग विद्यते। तस्मिन्नेव विभागे इयं सप्तदिवसीय पाण्डुलिपि विज्ञान कार्यशाला आयोज्यते। अस्याः कार्यशालाया यद्यपि दिवसद्वयम् अस्माभिः व्यतीतं तथापि कार्यशालायाः कृते तु अद्य एव प्रथमदिवसः। प्रथमदिवसे अस्माकं कृते ये निमन्त्रिताः विद्वांसाः सन्ति साक्षादेव मधुकेश्वरः। कुत इति चेत् व्याकरणशास्त्रे यद्यपि बहुनाधिसे पठपुत्र व्याकरणम् इमे आचार्य व्याकरणशास्त्रे तु निपुणाः, न केवलं निपुणः अपितु पारंपरिकरीत्या तत्र प्रौढमनोरमा इत्यादि ग्रन्थानां ग्रन्थान् आरभ्य तत्र भूषणसारादि ग्रन्थं यावत् एतेषाम् आचार्याणां तु तत्रैव पाण्डित्यम् अस्माभिः अवलोक्यते। सर्वत्र प्रायः अस्माभिः अवलोक्यते एतेषां शास्त्रीय वैदुष्यं, परन्तु अपरमपि वैदुष्यम् अस्ति यत् प्राशासनिकक्षेत्रेपि एतेषाम् अदुष्यम् एव वैदुष्यम् अस्माभिः अवलोक्यते। सम्प्रति तु केन्द्रीय संस्कृत विश्वविद्यालयस्य मुख्य परिसरे एव आचार्याः तत्र तत्तद् विभागे निदेशकाः, परन्तु तत्र कुलपति महोदयानां तु ओएसडी सर सत्यं वच्मि ओएसडी रूपेण अपि तत्र नियुक्ताः सन्ति। तत्तु दायित्वं, परन्तु तद् दायित्व सत्त्वेपि तेषां मुख्यं लक्ष्यं तु शास्त्राणामेव अध्ययनम् अध्यापनम् एवं शास्त्रेषु विद्यमानं तत्त्वानां तु प्रचारः प्रसारः एतेषां तदेव वैशिष्ट्यमस्ति। मित्रमणयः अपि वक्तुं शक्यते आचार्यः तत्तु अस्माभिः अवलोक्यते न केवलं शास्त्रे परन्तु तत्र प्रकाशनक्षेत्रे यादृशः नियमः अपेक्षते तेषां नियमानामपि परिचयः अस्माभिः प्राप्यते। अतः एतेषाम् इदमपि वैशिष्ट्यमस्ति। पाण्डुलिपिक्षेत्रेपि आचार्याणां साहित्यिकचौर्यविषयेपि आचार्याणां तु तादृशमेव ज्ञानविज्ञानं विद्यते यत्तु अस्माकं कृते तु उपकाराय भविष्यति इति अस्मदीयानां मतिः विद्यते। कार्यक्रमस्य साफल्याय शैविक शर्मा महोदयाः सम्प्रार्थ्यन्ते आगत्य तु मङ्गलाचरणं विदधतु इति। हरिः ओम्। तपस्विनो दानपरा यशस्विनो मनस्विनो मन्त्रविदः सुमङ्गलाः क्षेमं न विन्दन्ति विना यदर्पणम् तस्मै सुभद्रश्रवसे नमो नमः। सृष्टौ या सर्गा रूपा जगद्वनविधौ पालनीया च रौद्रे संहारे चापि यस्याः जगदिदमखिलं क्रीडनं या पराख्या पश्यन्ति मध्यमाथो तदनु भगवती वैखरी वर्णरूपा सा स्मद्वाचं प्रसन्ना विधिहरिगिरिशाराधितालङ्करोतु राधितालङ्करोतु।
धन्यवादः। यद् आरम्भोऽपि व्याकरणशास्त्रादारभ्य एव भवति, अत एव मङ्गलाचरणमपि परास् पश्यन्ति मध्यमा वैखरी इति शब्दचतुष्टयी या शब्दवृत्ति विद्यते, तदाधारीकृत्य मङ्गलाचरणमपि अत्र अभवत्। अस्तु, सम्प्रति तु आचार्याणां सम्माननाय तु तत्र विजयकुमार गुप्त महोदय पुनश्च तत्र जीवन भट्टराय महोदय प्रार्थ्यन्ते माल्यार्पणेन अंगवस्त्र प्रदानेन तु आचार्याणां स्वागतं भवति। अंतरायितमिरूपशान्तये शान्तपावनमचिन्त्य वैभवं तं नरं वपुषि कुञ्जरं मुखे मन्महे किमपि तुन्दिलं महः। अस्याः कार्यशालायाः ये च मार्गदर्शकाः विष्णुपदमहापात्रमहाभागाः, अन्ये च ये शोधार्थिनः, अहमपि शोधार्थी एव, यतोहि शोधः सर्वदा चलति, शोधः सर्वदा अपेक्षितश्च। केवल एतदर्थम् उपाद्यर्थम् इति न, जीवनेपि शोधः अपि यथा यावत्पर्यन्तं शोधं वयं करिष्यामः तदा विषयस्य दार्ढ्यं भवति। शोधे मुख्यतया किं भवति इति चेत् किमर्थम् इदम् इति प्रश्नः आयाति। शोधकरणस्य अथवा शोधछात्रस्य अथवा शोधार्थिनः मुख्यं लक्षणम् अथवा मुख्यः स्वभावः भवताम् अस्माकमपि सर्वेषाम् आदौ अयं स्वभावः स्यात्, किमर्थम् इदम्, अन्यथा विषयस्य अवगमनं न भवति। इदानीम् अस्माकं शास्त्रं वयम् अवलोकयामः, यानि शास्त्राणि वा भवतु, साहित्यं वा भवतु अथवा व्याकरणं वा भवतु, तत्र किं भवति, किमर्थम् इदम् इत्येव आरभ्यते। पश्यन्तु, एकम् अहं सर्वेषु शास्त्रेषु सामान्यतया एकम् उदाहरणं वदिष्यामि। यथा इदानीं वेदान्तशास्त्रं विद्यते। वेदान्तशास्त्रे आदिमं सूत्रं वर्तते अथातो ब्रह्म जिज्ञासा। तत्र प्रश्नः क्रियते, किमर्थं ब्रह्म जिज्ञासा कार्या इत्येव प्रश्नः। एवं चेत् शोधः तस्मादेव आरभ्यते। व्याकरणं यदि अवलोकयामः, यथा भवन्तः भाष्यम् अवलोकयन्तु, अत्र व्याकरणछात्राः स्युः, अथ शब्दानुशासनम् इति आरभ्यते। अथ शब्दानुशासनम् इति यदा आरम्भः भवति, किमर्थं शब्दानुशासनम् इत्येव प्रश्नः, आदावेव प्रश्नः आयाति। तत्रापि पुनः पश्यन्तु कीदृशः अत्र शोधः चलति इति चेत्, एतेषु सूत्रेषु अथवा एतेषु ग्रन्थेषु यत्र आरम्भः भवति, आरम्भे एकं शब्दम् अथवा एकं पदमादाय एव प्रश्नः भवति। अथ शब्दस्य को अर्थः इत्येव आरभ्यते। एवं साहित्यं यदि रससूत्रं यदि अवलोकयामः, विभाव अनुभावादि संयोगाद् रसनिष्पत्तिः यत् रससूत्रं वर्तते, कोऽयं संयोगः, कोऽयं विभावः। एवम् अतः अस्माकं सिद्धान्ते एव तादृशशोधस्य अवसरः। अधुनापि अस्माकं वैज्ञानिकक्षेत्रे वयं परिशीलयामः, किमर्थमिदम् इति शोधस्य आरम्भः भवति। एवञ्च शोधे मुख्यतया किं भवति इति चेत्, केवलं ज्ञानार्जनं न, शोधस्य ज्ञानं तु वयं ज्ञानस्य अधिगमं करिष्यामः, ज्ञानेन सह समाजस्य कः उपयोगः। शोधस्य प्रमुखम् उद्देश्यम् इदं वर्तते, ज्ञान अधीतस्य ज्ञानस्य अथवा गृहीतस्य ज्ञानस्य समाजे कः उपयोगः वर्तते इति मुख्यं भवति। यावत्पर्यन्तम् अधीतः अथवा अधीतः विषयः अथवा कृतस्य शोधस्य परिणामः समाजे यदि न स्यात्,
तस्य परिणामस्य अथवा अधीतस्य शोधस्य परिणामः समाजे यदि न दृश्यते तदा शोधस्य मूल्यं तथा न वर्धते। शोधस्य मूल्यं वर्धनीयं चेत् आदौ तत्र उपयोगः स्यात्। अतः मुख्यतया अस्माभिः इदम् अवलोकनीयं वर्तते, शोधे किं भवेत् इति चेत् समाजोपयोगः कदा भवति? समाजोपयोगः भवति चेत् तत्र शोधे सत्यता स्यात्, पारदर्शिता स्यात्। यावत्पर्यन्तं सत्यता नास्ति, वयं वदिष्यामः अस्य शोधस्य अयम् इदं प्रयोजनं वर्तते इति विवरणं करिष्यामः, किन्तु समाजे तस्य दर्शनं स्यात्। दर्शनं कदा भवति? कृते शोधे यदा सत्यता वर्तते अथवा पारदर्शिता वर्तते तदा समाजोपयोगी भवितुम् अर्हति। तावत्पर्यन्तं यदि अस्माभिः कृतश्चेत् वयमेव तद् दर्शयितुं शक्नुमः, किम् अस्य शोधस्य किं प्रयोजनं वर्तते, कृतेन शोधेन समाजस्य का उपयोगिता यदि न दर्शयिष्यामः तावत्पर्यन्तं शोधस्य किमपि प्रयोजनं भवितुं नार्हति। अतः शोधे किं भवेत् इति चेत् सत्यता स्यात्, एवं चेत् पारदर्शिता स्यात्। एतत् मुख्यं द्वयं भवद्भिः सर्वैः एतत् स्थापनीयम्। अस्माभिः अग्रे वयं शोधं यदि करिष्यामः, शोधप्रबन्धं लिखामः, शोधप्रबन्धे आदौ नैतिकता स्यात्, समाजोपयोगी च स्यात्, स च शोधप्रबन्धः, अपि च पारदर्शिता च भवेत्। अन्यथा एतत् त्रितयं तत्र मुख्यतया भवतां शोधे एते मुख्याः त्रयः बिन्दवः अवश्यं स्यात्। मह्यं यश्च विषयः दत्तः वर्तते अद्य, शोधप्रकाशनस्य नैतिकता। इदानीं शोधे नैतिकता स्यात्, कीदृशी नैतिकता अपेक्षिता? किमुच्यते चेत् तत्र रिसर्च पब्लिकेशन् एथिक्स् इति उच्यते। एथिक्स्, नैतिकता। वयं शोधकार्यं करिष्यामः अथवा शोधलेखं प्रकाशयामः, तत्र नैतिकता, कीदृशी नैतिकता अपेक्षिता? बहून् शोधलेखान् वयं लिखामः, किन्तु तत्र सर्वत्रापि नैतिकता वर्तते वा इति चेत् अधुना किं भविष्यति इति चेत् कश्चन चाट् जीपीटी युगश्चेत् तत्र योजयामः झटिति आगच्छति। न तत् असमीचीनमिति न वदामि, अवश्यं भवेत्। यतोहि कीदृश उपयोगः अस्माकं कृते सङ्ग्रहणीयश्चेत् महान् उपयोगः वर्तते, किन्तु कियत्पर्यन्तं तत्र सत्यता वर्तते इति अस्माभिः आलोचनीयम्। अवगतो वा? यथा इदानीम् एकम् उदाहरणं वदिष्यामि। चाट् जीपीटी मध्ये भवन्तः वेदस्य कालः कः इति उच्यते, अवगतो वा? तथा आगच्छति एवं क्रिस्तपूर्वं क्रिस्ताब्दम् एवमेवम् आगच्छति। वस्तुतः तत्र भारतीयता स्यात् इति चेत् अस्माभिः किं कर्तव्यं? सनातनी परम्परा खलु, कदा आरब्धा इयं श्रुतिः इति अस्माकं नास्ति, तादृशम् उत्तरं तत्रापि स्यात्। अतः अस्माकमपि दायित्वं वर्तते। नैतिकता अपेक्षिता, सत्यता अपि अपेक्षिता। सत्यता किं भवति इति चेत् सर्वेषाम् इदानीं कालः यश्च निर्णीतः, स च कालः तस्मिन् काले सत्यता स्यात् इति नास्ति खलु। तैरुक्तं चेत् अस्माभिः स्वीकृतं। केनचित् पाश्चात्येन उक्तम् अयं कालः, अस्य वेदस्य अयं कालः इति। किमर्थम् अयमेव कालः भवेत् इति अस्माभिः प्रश्नः न कृतः। अतः तैरुक्तम् इति कारणेन अस्माभिः परीक्षायामपि लिखितं क्रिस्तपूर्वं 2000 पूर्वं वेदस्य वेदकालः इति लिखितः। अतः एतादृशेषु नैतिकता आदौ स्यात्। शोधलेखे कीदृशी नैतिकता अपेक्षिता इति चेत् अत्र केचन सिद्धान्ताः वर्तन्ते। नैतिकता अनुसरणे केचन सिद्धान्ताः सन्ति। शोधलेखे वा भवतु अथवा शोधप्रबन्धे वा भवतु, मया शोधलेखस्य विषये उच्यते, अथवा तत् शोधप्रबन्धेपि भवन्तः संयोजयितुं शक्नुवन्ति। यतोहि शोधलेखे वा शोधलेखः शोधप्रबन्धे अयमेव
किम् इति चेत् व्यत्यासः उच्यते चेत् शोधप्रबन्धः दीर्घतया वर्ण्यते, तत्र विषयाणां निरूपणं दीर्घतया भवति, शोधलेखे दीर्घतया न भवति, तस्य साररूपेण शोधलेखे वयं विषयं प्रस्तुमः। अतः तत् अयमेव विषयविभागः वर्तते शोधलेखस्य शोधग्रन्थस्य। अतः उभयत्रापि किं भवेत् इति चेत् नैतिकता कीदृशी स्यात् इति चेत् आदौ सत्यनिष्ठा, तत्र सत्यता, ऑनेस्टी इति उच्यते। यथा इदानीं शोधलेखं लिखामः अन्यस्मात् स्वीकृत्य, यतोहि अन्यस्मिन् शोध इदानीम् अत्र देहल्यां कश्चन शोधप्रबन्ध अथवा शोधलेखः प्रकाशितश्चेत् केनचित् कोलकाता नगरे यत्र प्रकाशितं वर्तते तत् शोधलेखं स्वीकृत्य वयं तत्र भवामि इति चेत् अस्ति इति योजयामः। यदि योजयामश्चेत् योजयितुं शक्यते, न शक्यते इति, किन्तु तस्मिन् विषये तेन केन अभिप्रायेण स च शोधलेखः अथवा शोधप्रबन्धः लिखितः इति वयं ज्ञातुं न शक्नुमः। तेन लिखितम् अस्माभिरपि लिख्यते इति अस्ति इति स्थाने भवति अथवा भवति इति स्थाने अस्ति इति योजयामश्चेत् वाक्यविन्यासे परिवर्तनं स्यात्, किन्तु विषयविन्यासे तु परिवर्तनं तु न दृश्यते खलु। तत्र अतः किं न भवति, सत्य अथवा सत्यता तत्र निरूपयितुं वयं न शक्नुमः। इदानीं कश्चन केनचित् पृष्टश्चेत्, इदानीं शोधप्रबन्धः लिखितः, केनचित् पृष्टः कश्च विषयः भवतः अयं विषयः किमर्थं भवद्भिः स्वीकृतः अथवा अस्मिन् विषये के सिद्धान्ताः निरूपिताः यदि पृष्टश्चेत् वयं वक्तुं न शक्नुमः, समीचीनतया निरूपणं कर्तुं न शक्नुमः। अतः अस्माभिः स्वीकृते विषये अस्माकं अवगमनम् आदौ स्यात्। अवगमनं कदा भवति चेत् सत्यतया अथवा निष्ठतया अत्र कार्यं यदि करिष्यामः तदा अवगमनं भवितुम् अर्हति। अतः शोधप्रकाशने नैतिकतायाः आदिमः सिद्धान्तः वर्तते सत्यनिष्ठता। अवगतो वा? एवमेव मौलिकता, ओरिजिनलिटी इति उच्यते। मौलिकता अपि तत्र भवेत्। यथा अस्माभिः कश्चन शोधलेखः लिखितश्चेत् तत्र केचन विषयाः अस्माभिः स्वीक्रियते, किन्तु स्वकीयया भाषया अथवा विषयनिरूपणम् अस्माकमेव स्यात्, मूल्ययुक्तं स्यात्। अन्यथा किं भवति इति चेत् तेन लिखितं, यदा इदानीं वयं नैकान् शोधप्रबन्धान् परिशीलयामः, तत्र भवति प्रायः 10 शोधप्रबन्धान् वयम् एकत्र स्थापयामः। प्रस्तावना यत्र इदानीं व्याकरणशास्त्रस्य इतिहासः, साहित्यशास्त्रस्य इतिहासः, समान 10 शोधग्रन्थेषु समानता एव दृश्यते। तदा ज्ञायते अनेन अस्मात् शोधप्रबन्धः स्वीकृतः इति स्पष्टतया तत्र उल्लेखः भवति, ज्ञातुं शक्नुमः। इदानीं केनचित् लिखितं पाणिनेः कालः, वररुचेः कालः, तदनन्तरं रसगङ्गाधरस्य ग्रन्थकर्तुः कालः, एवं रूपेण लिख्यते, किन्तु स च कालः तेन यश्च कालः लिखितः अनेन अपि कालः लिख्यते। अपि च तत्रापि किं भवति चेत् तेन यत् फुट् नोट् इति उच्यते खलु, तत्र तेन यद् क्वचित् किं भवति चेत् त्रुटिवशात् पृष्ठसङ्ख्या 189 इति लेखनीयं भवति, 179 भवति, अयमपि 179 एव लिखति। वस्तुतः अयम् अथवा उल्लिखितः यः श्लोकः अथवा यश्च अथवा किम् उच्यते यद् किमपि वाक्यं यद् वर्तते कस्यां पङ्क्तौ वर्तते इत्यपि न परिशीलयति। अवगतः खलु? तथा कदापि न, तदा मौलिकता कथं भवति तत्र? यदि तेन लिखितं तत्तु शुद्धं वा अशुद्धं वा अथवा तत्र अस्ति वा तस्मिन् पुस्तके अस्ति वा इति यदि न परिशीलयामः तदा मौलिकता कथं भवितुम् अर्हति? अहम् एकमेव उदाहरणं वदिष्यामि। भवन्तः प्रसिद्धम् एकं श्लोकम् अहम् अत्र वदिष्यामि। जननी जन्मभूमिश्च स्वर्गादपि गरीयसी। अयं श्लोकः कुत्र वर्तते? सर्वे वदन्ति रामायणं, कुत्रापि रामायणं भवन्तः अद्यैव परिशीलयन्तु।
रामायणे कुत्रापि अयं श्लोकः नास्ति। अपि स्वर्णमयी लङ्का न मे रोचते लक्ष्मण जननी जन्मभूमिश्च स्वर्गादपि गरीयसी। सर्वे सर्वत्र येन के यं कमपि पृच्छतु स वदति रामायणे एवं वर्तते इति वदन्ति। किम् उच्यते चेत् गतानुगतिको लोकः इति उच्यते खलु। शोधे गतानुगतिको लोकः कदापि न भवति। तेन उक्तम् अतः मया अनुसरणीयम् इति कदापि न भवति। किमर्थम् अनुसरणीयम् इति प्रश्नः भवति। अयं श्लोकः अस्ति चेत् कुत्र वर्तते इति भवद्भिः अस्माभिर्द्रष्टव्यम्। अथवा कथम् आगत अयं श्लोकः कथं तत्र संयोजितः। यत्र मौलिक यश्च भवन्तः बरोडातः यत् प्रकाशितः अस्माभिः स्वीकृतः रामायणस्य क्रिटिकल् एडिशन् इति उच्यते। बरोडातः प्रकाशितः अयं मूलरामायणं सम्पूर्णतया बरोडा प्रकाशनं वर्तते। तत् किम् उच्यते क्रिटिकल् एडिशन् इति उच्यते। मौलिकयुक्तः मुक्तं रामायणं तदेव वर्तते भारते। एवमेव महाभारतस्य वर्तते भण्डारकर ओरियेण्टल् रिसर्च् इन्स्टिट्यूशन् पुणेतः प्रकाशितम्। एतद्द्वयं किम् उच्यते मूल अन्यत् सर्वमपि प्रकाशितं किन्तु तत्र किं भवति चेत् क्वचित् श्लोकाः संयोजिताः इति कारणेन तत्र रामायणे अयं श्लोकः नास्ति। यदि वयं फुट्नोट् मध्ये यदि स्थापयामः रामायणे वर्तते इति। किमर्थम् इति चेत् अस्माभिः न दृष्टम्। अस्माकं ज्येष्ठैः यतोहि अस्माकम् अपेक्षया शोधः पूर्वं शोधः तेन कृतः अतः तेन परिशीलितः स्यात् इति चेत् अस्माभिः किं क्रियते स च श्लोकः अत्र उल्लिख्यते। सोऽपि किं चिन्तयति मम पक्षे मम अग्रजः पूर्वं शोधः कृतः अतः तेन लिखितः मया अत्र लिख्यते। तथा शोधे कदापि न भवति। भवतः इदम् अथवा किमुच्यते चेत् इयं मौलिकता भवद्भिः अवश्यम् अनुसरणीया। तदा एव शोधे मौलिकता आगच्छति। यावत्पर्यन्तं भवतां ग्रन्थानाम् अवलोकनं तत्र इदानीं सर्वत्र गूगल् सर्च् मध्ये वा कुत्रापि ग्रन्थस्य अवलोकनं कर्तुं शक्नुवन्ति भवन्तः। अपि च तत्रापि विषयस्यापि एवमेव भवति। विषयस्यापि क्वचित् तेन विषयः स्वीकृतश्चेत् मध्ये त्यागः तु न भवति। अतः किञ्चित् परिवर्तनं कृत्वा तमेव विषयं वयं स्वीकरिष्यामः। अतः भवतां मुख्यं भवति मुख्यं लक्ष्यं विषयचयनेपि मौलिकता वर्तते। यावत्पर्यन्तं विषयचयने एव मौलिकता यदा न भवति शोधप्रबन्धे मौलिकता आगन्तुं न शक्नोति। ततः अतः केवल शोधलेखेन शोधप्रबन्धस्य विषयचयने एव मौलिकता स्यात्। अनेन कश्च उपयोगः वर्तते अथवा केनचित् अयं विषयः स्वीकृतो वा इति परिशीलनम् अवश्यं भवेत्। अतः एव इदानीं शोधग्रन्थस्य झटिति वयं करिष्यामः। अवलोकनं गुरुभिरुक्तम् अयं विषयः स्वीकरणीयः इति अनेनापि लिखितः। तथा न भवद्भिः मया अहं कं विषयं स्वीकृत्य इमं शोधप्रबन्धं कर्तुं शक्नोमि, मम सामर्थ्यं किम् इति। यदि विराट् कोहली सामर्थ्यं विराट् कोहली तस्य सविधे वर्तते चेत् अहमपि बैटिंग करिष्यामि चेत् तथा कर्तुं गच्छामि चेत् 0 मध्ये आगच्छामि। यतोहि तस्य सामर्थ्यं तस्य वर्तते। मम सामर्थ्यं अवगतो वा? अन्यस्मिन् मम क्षेत्रं किं, मदीयं सामर्थ्यं कुत्र वर्तते इति विचिन्त्य शोधः कर्तव्यः। अन्यथा भवतां शोधस्य दिशा एव अन्यत्र गच्छति। अन्यत्र तदा किं भवति, वर्षत्रयं भवति, कथञ्चित् उपाधिः अर्जनीयः इति कारणेन कथञ्चित् मित्रेण यदुक्तं स्वीकृत्य अन्यत् स्वीकृत्य स्थापयामः। तदा गुरोः से गुरुजी थोड़ा कर लीजिए इसको शोध प्रबंध को ऐसा न ये तु किं भवति चेत् अनेन भवद्भिः किमपि अर्जितं न स्यात्। इदानीं शास्त्रीय आचार्य उपाधिः क्रियते, उपाध्यानन्तरं किञ्चित् अधीयते। एवं क्रियते चेत् अत्र अधीतं शोधछात्रो भूत्वा किमपि नाधीतं तथा स्यात्।
अत्र प्राक्शास्त्री एव वरं भवति। तदपेक्षया छात्रस्य अपेक्षया प्राक्शास्त्री मध्ये एव भवद्भिः अधिकम् अधीतं, शास्त्री मध्ये एव अधिकम् अधीतं। शोधे तु किमपि नाधीतं, यतोहि केवलम् इतस्ततः स्वीकृत्य स्थापितम्। अतः मौलिकतायाः अतीव अपेक्षा वर्तते। तत्र अयमपि कश्चन नैतिकतायाः अयं सिद्धान्तः वर्तते। यतोहि किमर्थम् इति चेत् मौलिकतायाः तत्र कृतिचौर्यम् इति उच्यते। कृतिचौर्यम् अधिकं भवितुम् अर्हति। इदानीं यत्र चाट् जीपीटी उपयुज्य अथवा ग्रोसी बहु अत्र एप्स् वर्तन्ते, एप्लिकेशन् अपि सन्ति, किन्तु तत्रापि मौलिकता अस्ति वा इति भवद्भिः परिशीलनीयं। तेन यदुक्तं तत्र ग्रन्थस्य परिशीलनं, मूलग्रन्थस्य अध्ययनं, मूलग्रन्थानां परिशीलनं, तदा एव मौलिकता। न चिन्ता नास्ति, न चिन्ता नास्ति, तथा एतद् नास्ति, चिन्ता नास्ति, पृच्छतु। यदा ग्रन्थानाम् अध्ययनं यदा करिष्यामः, यदा इदानीम् एकं सूत्रम् अथवा एका पङ्क्तिरागता, इयं पङ्क्तिः कुत्र वर्तते भवद्भिर्न ज्ञातं, किन्तु भवद्भिः अन्यत्र अन्यस्मिन् शोधप्रबन्धे दृष्टः, अयं श्लोकः दृष्टः अथवा इयं पङ्क्तिर्दृष्टा, स च पङ्क्तिः अथवा स च ग्रन्थ अथवा स च श्लोकः तस्मिन् ग्रन्थे अस्ति वा इति भवद्भिः परिशीलनीयम्। अपि च तस्य श्लोकस्य कः भावः वर्तते इत्यपि परिशीलनीयम्। अन्यथा स च श्लोकः दत्तः इति कारणेन तत्र सामञ्जस्यम् अस्ति वा इत्यपि परिशीलनीयम्। अवगतो वा? अन्यथा किं भवति इति चेत् तेन लिखितं मयापि लिख्यते इति चेत् तदा तस्य मौलिकता न भवति। यतोहि तेनापि परिशीलितम् इति भवन्तः न जानन्ति खलु। तेन अन्येन येन शोधप्रबन्धः लिखितः तेन परिशीलितो वा इति भवतां ज्ञानं तु नास्ति। अतः अपि च क्वचित् किं भवति इति चेत् अन्यदपि उदाहरणं वदिष्यामि। तेन इदानीम् अभिज्ञानशाकुन्तलम् इति स्वीकरोतु। अभिज्ञानशाकुन्तलस्य बहूनि प्रकाशनानि सन्ति। तत्र व्याख्यासहिताः अथवा व्याख्यासहितानि बहूनि प्रकाशनानि उपलभ्यन्ते। तेन किं प्रकाशनं गृहीतम् अथवा कश्चित् ग्रन्थः स्वीकृतः इति भवतां ज्ञानं नास्ति। यदि तेन उल्लिखितश्चेत् किञ्चित् परिशीलयितुं शक्नुवन्ति। इदानीं तस्मिन् ग्रन्थे पृष्ठसङ्ख्या 127 मध्ये वर्तते इति चिन्तयतु, अन्यस्मिन् मध्येपि 127 मध्ये भवेत् इति नियमः न अस्ति वा? क्वचित् किं भवति चेत् पाठभेदात् स च श्लोकः एव न भवितुं नार्हति। अभिज्ञानशाकुन्तले एव एकं श्लोकम् उदाहरणत्वेन वद, न खलु बाणं सन्निपात्योऽयमस्मिन्। अयं श्लोकः क्वचित् अभिज्ञानशाकुन्तल एडिशन् मध्ये न दृश्यते एव। भवन्तः परिशीलयन्तु, गत्वा लैब्ररी मध्ये गत्वा परिशीलयन्तु। राघवभट्टस्य अतीव श्रेष्ठं व्याख्यानमिति विज्ञानशाकुन्तलस्य वर्तते, किन्तु क्वचित् तत्र स च श्लोकः न दृश्यते एव। इदानीं भवद्भिः किं लिख्यते? तेन राघवभट्टव्याख्याने वर्तते, किन्तु स च श्लोकः एव नास्ति चेत् तस्मिन् ग्रन्थे कथं मौलिकता भवितुमर्हति? अथ एतदर्थं ग्रन्थस्य परिशीलनं भवद्भिः कर्तव्यम्। यः कोऽपि किमपि तत्र भवति चेदपि, यतोहि एडिशन्स् अथवा प्रकाशनानि क्वचित् किं भवति चेत् क्वचित् तेन अनवधानेनापि क्वचित् भवति, अथवा लेखने अनवधानवशादपि क्वचित् भवेत्। यतोहि अधुना न, अनवधानं तु पूर्वकाले, यतो मनुष्यश्चेत् क्वचित् तस्य किं भवति इति चेत् मनसः शैथिल्यं क्वचित् जायते। क्वचित् केन 177 इति लेखनं चेत् 137 इति लिखति। अवगतु? अतः ग्रन्थस्य परिशीलनेन मौलिकता वर्धते, मौलिकता तिष्ठति। अतः तत्र अन्यः मार्गः, कोऽपि अन्यः मार्गः नास्ति। मौलिकतायाः निर्धारणे भवद्भिरेव परिशीलने, अन्यः यः कोऽपि मार्गः नास्ति। भवद्भिरेव ग्रन्थः अन्वेषणीयः, भवद्भिरेव तत्र पङ्क्तिः अन्वेषणीया,
भवद्भिरेव ग्रन्थस्य विषयः चेतव्यः। इयं मौलिकता इति उच्यते। अपि च मौलिकतायाम् अन्योपि तत्र कृतिचौर्यम् इति मया अग्रे स च विषयोपि आयाति। कृतिचौर्यं मुख्यतया वर्तते। तो मौलिकतायाम् अद्य इयं स्थितिर्वर्तते कृतिचौर्यं सः स्वकीयः अयं मूललेखकः स्वयमेव वक्तुं न शक्नोति मया अयं शोधलेखः लिखितो अथवा शोधप्रबन्धः लिखितो। यतोहि तादृशं परिवर्तनं भवितुमर्हति करिष्यन्ति। केनचित् इदानीम् अगर्तला मध्ये त्रिपुरा मध्ये केनचित् शोधप्रबन्धः लिखितः। कति जनाः अत्र देहलीस्थः जनाः जानन्ति अयं शोधप्रबन्धः पूर्वमेव लिखितः। अयं यः शोधं करोति सः ततः स्वीकृत्य किञ्चित् अत्र स्थापयति चेत् कर्तुमेव न शक्नुमः। अतः तदर्थमेव इदानीं किं जातं प्लेगरिसम् इत्यादिकं तत्र साफ्ट्वेर् इत्यादिकम् आगतं वर्तते। तथापि कृतिचौर्ये मौलिकता कदापि भवितुं नार्हति। तत्र उपाधिः भवितुम् अर्हति किन्तु तस्य मौलिकता अत्र नास्ति। अतः कृतिचौर्यमपि बहु मुख्यं वर्तते। तदपि भवद्भिः आलोचनीयमस्ति। कदापि कृतिचौर्यम् अस्माभिः न कर्तव्यम्। एवम् अन्यद् वर्तते पारदर्शिता। किमुत ट्रान्स्परेन्सी। मया अयं शोधः अनेन प्रकारेण लिखितः अथवा अनेन प्रकारेण अयं शोधग्रन्थः अथवा शोधलेखः निरूपितः इति ट्रान्स्परेन्सी भवेत्। अयं क्रमः तत्र पश्यन्तु अत्र चैन् सिस्टम् वर्तते। एतत् सर्वमपि चैन्। पारदर्शिता कथम् आयाति चेत् पूर्वं भवेत्। यथा इदानीं विभाव अनुभाव व्यभिचारी संयोग रसनिष्पत्ति इति वर्तते खलु। विभाव अनुभाव व्यभिचारी एतत् त्रितयमपि अपेक्षितम्। एकं यदि अपगतं चेत् रसनिष्पत्तिर्न भवति इति तात्पर्यं। तद्वत् अत्रापि यथा मौलिकता न भवति शोधप्रबन्धे तावत्पर्यन्तं पारदर्शिता तु, यतोहि सः भीतिम् अनुभवति खलु, सः जानाति खलु अत्र मौलिकता नास्ति इति जानाति चेत् पारदर्शिता कथं भवितुमर्हति। अतः शोधप्रबन्धे शोधलेखे वा पारदर्शिता अतीव अपेक्षिता। पारदर्शिता अपि बहु, यतोहि पारदर्शिता यावत्पर्यन्तम् अस्मिन् शोधप्रबन्धे एते विषयाः वर्तन्ते। अयं विषयः मया निरूपितः, अयं नूतनः विषयः वर्तते। अधुनापि भवन्तः परिशीलयन्तु, भवताम् अग्रे उपयोगाय भवति। एतादृशः विषयः भवद्भिः अन्वेषणे। यथा इदानीं किमुच्यते चेत् पर्फ्यूम्, संस्कृतक्षेत्रे पर्फ्यूम् सौगन्धिकम् अथवा सुगन्ध इति उच्यते खलु। तत्र कति शोधप्रबन्धः आगतः अवगतो वा? इदानीं किमुच्यते चेत् प्रतिदिनं पर्फ्यूम् अड्वर्टैस्मेण्ट् मध्ये पश्यन्तु, नूतन पर्फ्यूम् आगच्छन्ति। अवगतो वा? किन्तु तस्य निर्माणं कीदृशं स्यात्? यतोहि अधुना आधुनिककाले तस्य निर्माणं कथं भवितुम् अर्हति इति एकं हिण्ट्स् यच्छन्ति चेत् तेन समाजस्य कृते उपयोगः वर्तते। कास्ट्यूम् डिज़ैन् वर्तते, अपि च अन्यद् वर्तते किम् इति चेत् हेर् डिज़ैन् अस्ति। हेर् डिज़ैन् कति शोधप्रबन्धाः कृता हेर् डिज़ैन् मध्ये। हेर् डिज़ैन् इदानीं प्रतिदिनं, यतोहि एकैकस्य बालिकाः जानन्ति परिस्थितिविषये। अस्माकं नाटकं यदि भवन्तः परिशीलयन्तु, कस्यां कस्यां परिस्थितौ कीदृशी वेणीधारणा भवति, कथं वेणीधारणं कुर्वन्ति। यतोहि इदानीं तस्य स्कोप् कुत्र वर्तते चेत् भवतां फिल्म् इण्डस्ट्री मध्ये अधिकं स्कोप् वर्तते हेर् डिज़ैन् कास्ट्यूम् डिज़ैन् मध्ये। यतोहि अस्माकं भारतस्य अस्माकं वेशभूषा कीदृशी स्यात्, अस्माकं वेणीधारणं कीदृशी स्यात् इति के निर्धारणं कुर्वन्ति चेत् कार्पोरेट् यत् उच्यते ते एव निर्धारणं कुर्वन्ति। अद्यापि वयं कम् अनुसरामश्चेत् एकं मॉडेल् अपेक्षितं, तस्य अनुसरणं करिष्यामः। अवगतो वा? यथा इदानीं मया इदानीं किम् उच्यते, भगवा जाकेट् धृतं चेत्, मोदी यत् धृतं चेत् सर्वे 10 जनाः धरन्ति खलु, धरन्ति वा न वा? पश्यन्तु कति जनाः न धरन्ति।
मोदी जाकेट् इत्येव आगतं खलु मार्केट् मध्ये पश्यन्तु भवन्तः एयरपोर्ट मध्ये वा अथवा गच्छन्तु मोदी जाकेट् सर थोड़ा दिखा दीजिए मोदी जाकेट् तुरंत दिखाएगा किमर्थम् इति चेत् ब्रांड इति उच्यते अवगतो वा तादृश स्कूप् अस्माभिः तदेव परिशीलयन्ते कुत्र वर्तते कीदृशं स्यात् तद् भवन्तः तत् समाजोपयोगि स्यात् तदा तेषामपि अवगमनम् अत्र भवितुमर्हति अवगतो वा अतः तदा कदा भवितुमर्हति चेत् तत्र पारदर्शिता एवं मौलिकता एतादृशविषयाः भवतां शोधप्रबन्धे यदि भवति तदा एव एतत् तदनुगुणमेव समाजोपयोगी भवति तदनुसरन्ति केवलं तत्रापि इदानीं वेणी विषयः वर्तते इति चेत् केवलम् अस्माकं किमिति चेत् संस्कृतशास्त्रे अथवा संस्कृतसाहित्येषु एते विषयाः वर्तन्ते इति केवलम् उच्यते इति न भवति आधुनिककाले तस्य उपयोगं कथं वयं कर्तुं शक्नुमः इत्यपि भवद्भिः निरूपणीयम् चित्रमाध्यमेन भवितुमर्हति अवगतु इदानीं सुगन्धिकापि कास्ट्यूम् पर्फ्यूम् कथं निर्माणं भवति तत्र चित्रमाध्यमेन भवितुमर्हति अथवा वस्त्रधारणं भवति वस्त्रधारणं चित्रमाध्यमेन भवितुमर्हति एवं यदा निरूपयामः तदा मौलिकता अपि वर्धते पारदर्शिता अपि भवति तेन किम् उच्यते चेत् तत्र पारदर्शितायाः अवगमने एतत् सर्वमपि एते विषयाः तत्र अनुयोजयितुं शक्नुमः एवम् अन्यत् किमुच्यते चेत् सन्दर्भः प्रॉपर साइटेशन इति उच्यते प्रॉपर साइटेशन सन्दर्भ अयं श्लोकः अस्मिन् ग्रन्थे अस्मिन् श्लोके निरूपितः अपि च तत्र किं सन्दर्भे ग्रन्थोपि योजनीयः ग्रन्थस्य निरूपणम् इदानीं किमुच्यते चेत् ग्रन्थः कश्चन ग्रन्थः मया स्वीकृतः तस्मिन् ग्रन्थे कस्मिन् पृष्ठे वर्तते स च ग्रन्थः प्रकाशकः कः कस्मिन् वर्षे प्रकाशितम् एते सर्वा अत्र ये सर्वे विषयाः तत्र भवेयुः निरूपणे प्रॉपर साइटेशन यावत् पर्यन्तं न भवति तावत् पर्यन्तं तत्र अनुमानमेव भवति अयं विषयः अत्र वर्तते इदानीं संविधाने अयं विषयः वर्तते इति प्रॉपर भवतां सन्दर्भः भवति चेदेव भवन्तः स्वीकर्तुं शक्नुवन्ति यथा गूगल मध्ये 32 मिनिट्स् दर्शयति चेत् अस्मिन् क्षेत्रगमने भवन्तः गच्छन्ति चेत् 32 मिनिट्स् इत्येव भवन्तः प्रॉपर सन्दर्भं सः वदति किमर्थम् अत्र 32 मिनिट्स् दर्शयति चेत् तत्र क्वचित् ट्राफिक् जाम् अस्ति इति दर्शयति अरे भवन्तः इदानीं अरे 10 मिनिट्स् गमने 10 मिनिट्स् अपेक्षितं किन्तु 32 कथं प्रदर्शयति इति चेत् क्वचित् तत्र रेड् येल्लो इत्य ग्रीन् इत्यादिकं प्रदर्शयति रेड् अस्ति चेत् अत्र ट्राफिक् जाम् अस्ति इति तेन कारणेन अत्र अस्माकं विलम्बः जायते एवमेव अस्माकं शोधप्रबन्धेपि सन्दर्भः सम्यक्तया स्यात् शोधग्रन्थे वा भवतु शोधलेखे वा भवतु सन्दर्भः तत्र सन्दर्भेषु किम् उच्यते फर्स्ट सोर्स सेकंड सोर्स इति उच्यते केचन फर्स्ट सोर्स इत्युक्ते मूलग्रन्थात् यथा मूलग्रन्थे उल्लिखितः स एव अत्र स्वीकृतः क्वचित् किं भवति इति चेत् ज्येष्ठैः पूर्वसूरिभिः अथवा पूर्वज्येष्ठैः या च पङ्क्तिरुक्ता तस्य स्वीकरणम् उच्यते तस्य किम् उच्यते चेत् सेकेंड सोर्स इति उच्यते अत्र कुत्र अस्माभिः सर्वदा फर्स्ट सोर्स मूलं स्रोतः यः उच्यते प्रमुखः मूलस्रोतः तदेव स्वीकर्तव्यम् यदा द्वयमपि उपलभ्यते तत् द्वयोर्मध्ये किं श्रेयः इति चेत् तत्र मूलस्रोतः एव श्रेयः द्वितीयस्रोतसः तादृशं प्राबल्यं नास्ति यतोहि मूलस्रोतः इदानीं दर्शने वा भवतु अथवा व्याकरणशास्त्रे वा भवतु महाभाष्ये वा भवतु अथवा रसगङ्गाधरे वा भवतु मूलस्रोतः स्रोतसः एव विषयाः अस्माभिः आदर्ते अथवा स्वीकर्तव्याः एतत् किम् उच्यते चेत् मूल अत्र सन्दर्भ
सैटेशन् प्रापर् सैटेशन् इति उच्यते। एवमेव अन्य अपि विषयः, इदानीं केचन शोधलेखम् अथवा शोधप्रबन्धं लिखामः, अन्यस्य पुस्तकस्य अथवा अन्यस्य ग्रन्थस्य सहायं स्वीकरिष्यामः। इदानीं किं भवति इति चेत् मया रसगङ्गाधरे रसनिरूपणम् इति कश्चन विषयः मया स्वीकृतः इति चिन्तयतु। अन्यः साहित्यदर्पणे रसविषयः इति स्वीकरिष्यति। परस्पर अत्र सम्बन्धः वर्तते, विषयः भिन्नः। पश्यन्तु, विषयस्य भिन्नता वर्तते, किन्तु परस्पर सम्बन्धस्तु अस्ति। यतोहि तत्रापि रसनिरूपणं वर्तते, अत्रापि रसनिरूपणं वर्तते। तेन कथं निरूपितः इति भवतां कृते कश्चन मार्गः दृष्टः भवति। इदानीं तस्य मार्गस्य अन्वेषणं तेन कृतं खलु। इदानीम् अस्मिन् मार्गे कश्चन मार्गः तेन अन्विष्टः, स च मार्गः अस्माभिः परिशीलितः। परिशीलनार्थमपि तत्र तेषां कृते तेन अयं विषयः उल्लिखितः इति तेषां धन्यवादार्पणम् इति उच्यते, धन्यतासमर्पणम्। तद् अवश्यम् अस्माभिः कर्तव्यं शोधे। इदानीं भवद्भिः स्वीकृतः यः विषयः अन्येन क्रमेण निरूपयति, अथवा अन्यस्मिन् ग्रन्थे तं विषयं निरूपयति भिन्नरूपेण, किन्तु भवद्भिः सहायस्तु स्वीकृतः। अवगतो वा? अतः तस्यैव किम् उच्यते चेत् ऑथरशिप एथिक्स इति उच्यते। ऑथरशिप एथिक्स, यतोहि स च ग्रन्थः अन्येन लिखितः, किन्तु भवद्भिः स च मार्गः भवद्भिरपि स्वीकृतः। अतः तस्य अयं मार्गोऽपि भवद्भिः किमुच्यते ऑथरशिप एथिक्स अपि अत्र उल्लेखः कर्तव्यः। यदि भवद्भिः अस्य अन्यस्य लेख अथवा अन्यस्य लेखस्य अध्ययनं कृतम्, अथवा अन्यस्य शोधप्रबन्धस्य अध्ययनं कृतम्, अथवा कश्चन विषयः अस्माभिः स्वीकृतः, कः विषयः स्वीकृतः तदर्थम् अत्र तस्य सहायतार्थम् अथवा धन्यवादम् अहं व्याहरामि। अत्र अस्मात् स्वीकृतः इति उल्लेखः अवश्यं भवतां शोधप्रबन्धे वा अथवा शोधलेखे वा सूक्ष्मरूपेण स्यादेव। तस्यैव किमुच्यते चेत् अत्र सहलेखन अथवा ऑथरशिप एथिक्स इति उच्यते। अन्यः विषयः, इदानीं पुनरावृत्तिः, अवॉइड डुप्लिकेट पब्लिकेशन। इदानीं क्वचित् किं भवति चेत् मया शोधलेखः लेखनीयः इति कृते एक एव लेखः अत्र देहली मध्ये कश्चन किम् उच्यते चेत् शोधपत्रिका वर्तते, तत्र यच्छामः, तमेव शोधलेखम् अन्यत्र यच्छामः, स एव, यतोहि इदानीं शोधलेखद्वयं जातम् इति चिन्तयन्ति। वस्तुतः तद् भवितुं नार्हति। तो किमुच्यते चेत् तस्य तादृश किमुच्यते चेत् अफेन्स् वर्तते अधुना। तत् यदि एक एव शोधलेखः उभयत्रापि यतोहि किमुच्यते चेत् अंडरटेकन् स्वीक्रियते अधुना किं भवति, अयं शोधलेखः किमर्थमिति चेत् तस्य अथॉरिटी यत् वर्तते तस्य शोधप्रकाशकस्य भवति। अवगतो वा? शोधप्रकाशन, इदानीं मम शोधलेखः इदानीं कास्ट्यूम् डिज़ैन् मध्ये मया कश्चन शोधलेखः लिखितः, यद्यपि कॉपीराइट मम अपि स्यात्, लेखस्य मम स्यात्, किन्तु यः यत् प्रकाशनं कृतं तस्यापि अथॉरिटी भवति। अतः तस्य यदि कश्चन नूतनविषयश्चेत् अतः उभयत्रापि प्रकाशनं कर्तुं न शक्यते। अतः तादृशः शोधप्रबन्धेपि एवमेव भवति। समान शीर्षकयुक्तः कश्चन शोधप्रबन्धः अस्मिन् विश्वविद्यालये यदि स्यात्, सैव समान शीर्षकयुक्तः यदि केन्द्रीय विश्वविद्यालये कश्चन अन्येन समर्प्यते चेत् सः शोधप्रबन्धः निरस्तः भविष्यति। समान, इदानीं रसगङ्गाधरे अथवा अलङ्काराणां निरूपणम् इति कृतम्, अथवा तदेव शोध शीर्षकं स्वीकृत्य केन्द्रीय संस्कृत विश्वविद्यालये यदि समर्पितं चेत् स च शोधग्रन्थः निरस्तः भविष्यति। अतः एतत् पुनरावृत्ति विषये अवश्यं भवद्भिर्ज्ञातव्यं। यतोहि वयमपि न जानीमः कुत्र इदं प्रकाशनम् तत्रापि शोधप्रबन्धस्य अपेक्षया यदि शोधप्रबन्धेषु किं भवति चेत् विश्वविद्यालयः अस्मात्
विश्वविद्यालये एते शोधप्रबन्धाः अस्मिन् मासे वा अथवा अस्मिन् वर्षे वा अत्र समर्पणं शोधप्रबन्धस्य समर्पणं सञ्जातम् इति अत्र नोटिफिकेशन् इत्यादिकं यच्छन्ति, सूचनां यच्छन्ति। किन्तु शोधलेखस्य विषये तथा भवन्तः कर्तुमेव न शक्नुवन्ति। यतोहि शोध अत्र पत्रिकाः बह्व्यः वर्तन्ते, कुत्र भवन्तः अन्विषन्ति। अतः इदानीं किं जायते चेत् अस्य गूगल ट्रांसलेट एतद् भवति, सर्च गूगल सर्च सर्चेबल फॉर्मेट मध्ये इदानीम् आगच्छति। शोधलेखः पैथान इत्यादिषु सर्चेबल फॉर्मेट मध्ये स्थापयन्ति। किमर्थमिति चेत् झटिति अयं शोधलेखः गूगल मध्ये स्थाप्यते चेत् गूगल सर्च मध्ये वा गूगल सर्चेबल फॉर्मेट मध्ये आगच्छति चेत् तद् भवद्भिः स्थापनीयं। यतोहि तदा किं भवति इति चेत् इदानीं भवद्भिरेव परिश्रम्य कश्चन शोधलेखः लिखितः। भवन्तः एव चिन्तयन्तु, भवद्भिः अनेके ग्रन्थाः अवलोकिताः, शोधग्रन्थः लिखितः। स च शोधग्रन्थः अन्येन यदि समर्प्यते चेत् कीदृशः भवेत्? यः मूलस्य भवद्भिः यश्च श्रमः कृतः तस्य श्रमस्य ओके ओके अच्छा, हिंदी के भी है, हिंदी ओके ठीक है, दोनों बता देंगे। हिंदी समझ में आ रहे हैं ना आपको? हिंदी वाले अवगम्यते खलु? अत्र इंग्लिश हिंदी छात्राः कति वर्तन्ते? कितने लोग हैं? अच्छा, समझ में आ रहे हैं ना? हाँ ठीक है। इसके लिए आपका जो शोध लेख अथवा शोध प्रबंध जो लिख रहे हैं उसमें क्या ट्रांसपेरेंसी से पुनरावृत्ति नहीं होना चाहिए। बार बार वही लेख है दूसरे शोध पत्रिका में देना, वही शोध अथवा शोध शीर्षक को लेके शोध प्रबंध लिखना अथवा समर्पण करना, ऐसा नहीं करना चाहिए। ये अवॉइड करना है, ये नैतिकता के विरुद्ध है, शोध प्रकाशन के नैतिकता के विरुद्ध है। और उसमें और भी एक है हमारे लिए अकादमिक जो प्रतिष्ठा रखने के लिए, जो विश्वविद्यालय का जो भी यहाँ पर हो रहा है, आपका भी प्रतिष्ठा होगी लेकिन उसी संस्था का भी प्रतिष्ठा होगी है ना। जो समर्पण हम कर रहे हैं, जहां से आप शोध कार्य कर रहे हैं, उसका संस्था का भी एक प्रतिष्ठा होती है। यहाँ से उनका एक मन में विश्वास है, समाज में ये जो विश्वास है, हम जो पुराण अभी जो देखिए आप पुराण प्रवचन करते हैं, पुराण प्रवचन में इतने लोग विश्वास करते हैं क्योंकि जो कहे मतलब वो सत्य से कह रहे हैं, ये शास्त्र में हमारे उल्लेख है करके उसको वो उसमें आपके ऊपर जो भरोसा रखे हैं वो भरोसा बहुत अटूट, कुछ भी बात करना, कुछ भी लिखना, ऐसा नहीं होता। उसमें हमारे शास्त्र में जो लिखा है कि उससे क्या होता है, उसका परिणाम जो है अलग होगा। अब जो कहीं जो विषय कह रहे हैं, जो विषय ही उस ग्रंथ में नहीं है, बाद में वो जो भी आके उसको शोध किया उस विषय वहां पर नहीं होगा। आपके सामने आकर सर बताइए कहाँ पर, इस ग्रंथ में कहाँ पर है? आपने पहले कहा था, अभी तो क्या रिकॉर्डिंग भी होता है, कहाँ आप पत्रिका प्रकाशन भी हुआ, मान लीजिए प्रकाशन किया, कोई आपके पास आके गुरुजी आपने जो लिखा है ये वाक्य कोई ग्रंथ में नहीं है, इस ग्रंथ में नहीं मिल रहा है, कहां से, आप कैसे बताया? अब तभी क्या होगा, आपके पास कोई उत्तर नहीं, निरुत्तर हो जाएंगे। इसके लिए पहले लिखने के उसमें हम पहले करे, एक सुभाषित है, शतम वद सहस्रम मा लिखा। जो बोलते हैं, बोलने में जो क्या होता है उसको कैसे भी आप इंटरप्रिटेशन कर सकते हैं, लेखन में कभी भी इंटरप्रिटेशन नहीं होता है। देखिए उसको बहुत सोच समझ कर लिखना पड़ता है, क्योंकि आप जो लिखे हैं वो क्या होगा, उस उल्लिखित हो जाएगा। आपको यहाँ जा रहा है, अयम छात्रः अत्र गच्छति इति चेत् लिखामश्चेत् कश्चन कुत्र गच्छति इति प्रश्नः भवद्भिरेव लिखितं, मया न कृतं। मैं यहाँ जा रहा है करके उसका संदर्भ
जो बोलने के तरीके में दूसरे संदर्भ में कहा गया था, बोलने में ऐसा नहीं बोला था मैंने, दूसरे तरीके से बोला था करके कह सकते हैं। जो बोलने का जो है, वाणी जो है संदर्भानुगुण होता है। लेखन को आप संदर्भ को कैसे ग्रहण करते हैं उसी में निर्भर है। इसके लिए जो है लेखन जो है वो उसमें क्या है, पारदर्शिता होनी चाहिए और सत्यनिष्ठता होनी चाहिए। इसके लिए उसमें अकादमिक जो समय है वो भी जुड़ी है, क्योंकि आपको जो लेखन में उसका भी प्रतिष्ठा होती है, आपका भी प्रतिष्ठा होती है, उसमें ग्रंथकारों का भी प्रतिष्ठा होती है। सभी जो है विषय है उसमें इन्वॉल्व है। ये मुख्यतया जो ये बिंदु जो है आपके शोध लेख और शोध प्रबंध में अब ये मुख्य विषय मेन जो है मूल्य युक्त समाजोपयोगी। अब जो भी लिख रहे हैं, जो भी विषय लीजिए, लेकिन उसमें आप नूतन विषय का आप जो आगे शोध करने वाले हैं, शोध प्रबंध, शोध ग्रंथ या शोध चयन विषय को चयन करने वाले हैं, उस शोध चयन में शोध विषय लीजिए, उसका पहले अध्ययन कीजिए, ये विषय मेरे द्वारा हो सकता है या नहीं, मैं लेकिन मेरा सामर्थ्य इस विषय पर है या नहीं, ये विषय नवीन है या नहीं, यह विषय समाजोपयोगी है या नहीं, इसमें इस विषय में मौलिकता है या नहीं, इसको अवश्य आप मन में रखना है और इसको आप शोध प्रबंध में करना चाहिए। क्योंकि आपके मन में ये होता है शोध तो आसान है, करके चले जाएंगे, उपाधि मिल जाएगा। ऐसे उपाधि तो होगी, उसमें तो आपको सीधा नहीं करना है, उस उपाधि तो होगा ही होगी, लेकिन विषय पर जो है आपको इसको हेल्प कब आ जाएगा, एक आज का जो स्थिति है वो कल ही ऐसी स्थिति होगी ऐसा नहीं। आपने जो लिखा है उस विषय पर ही ज्यादा ये हो सकता है, विषय का ढूंढने के लिए कोई आ जाएगा, ऐसा हम समझते हैं। ये कोई इसको कौन देखने वाला कौन है, लेकिन हम सोचते हैं कोई देखने वाला, लेकिन 100 लोग हमको देखते रहते हैं। अभी सभी सोचते हैं ये शोध प्रबंध लिखेंगे, शोध ले, कौन देखने वाला है, कौन देखेगा ही नहीं। लेकिन वो देखने वाला 100 लोग देखते रहते हैं, वो सोचेंगे अरे ये नया शीर्षक है, एक बार देखेंगे। ऐसे देखने वाले बहुत लोग होते हैं। हाँ, नया वाला लिखा है, कोई एआई के बारे में लिखे, एआई के बारे में है, ये थोड़ा पढ़ेंगे। वो पढ़ने के बाद कुछ नहीं है, एज इट इज वो चैट जीपीटी में जो मिला है वही यहाँ पर आप पेस्ट किया, कॉपी पेस्ट कर लिया, तो भी क्या होगा, कुछ नहीं, ऐसा ही लिखते हैं, संस्कृत में ऐसा ही होता रहता है करके कहेंगे। इसके लिए आप ये मन में रखिए, जो भी शोध लेख, शोध प्रबंध जो लिखिए, मूल ग्रंथ को अच्छी तरह से पढ़िए, उससे आप विषय का ग्रहण कीजिए। और उसमें एक है, आप उसमें जिज्ञासा करनी अपेक्षित है। बिना जिज्ञासा आप शोध का पूर्ति कभी भी नहीं कर सकते। कोई विषय हो, कोई विषय क्या है, शोध लेख हो, कोई विषय हो, आप पूछने जब पूछेंगे तभी पूछने में क्या होता है, वितंड नहीं होना चाहिए। जो पूछने से क्या होगा, कोई आप शोध लेख लिखा है, उस शोध लेख में कोई बता दिया इस शोध विषय में ये गलती है, कोई आपको कमेंट किया या बता दिया, ठीक है, गलती होगा तो उसको स्वीकार कीजिए ना। स्वीकार करने से क्या होगा, नहीं है उसमें क्या नहीं है, मैं जो पढ़ा हूं उसी ग्रंथ में ऐसा ही है करके जो वितंड करके, वाद नहीं है वो वितंडा, ठीक है ना। मैं जो ग्रंथ लेकर हूं उस ग्रंथ में यही पंक्ति है, इसमें नहीं होगा तो वो देख सकता है, ठीक है, होगा तो आप उस सही करने में क्या है। ये वाक्य ठीक नहीं था, इसके लिए ठीक है, मैं इसको आप अगले जो ये होगा इस विषय को, इससे क्या होगा, आपको नया विषय भी मिल गया, आपको पता चल गया ये वाक्य जो ये पंक्ति है, ये पंक्ति उस ग्रंथ में नहीं है, अथवा ये पंक्ति को मैं ऐसे समझ गया था, लेकिन इस पंक्ति का अर्थ ऐसा नहीं है, ये आपके मन में आया। इसके लिए ये भी एक एथिक्स में आ जाता है, आप जो गलती हुआ है, गलती को स्वीकार करना। शोध प्रबंध में हो, कोई कह दिया, उस शोध प्रबंध में, शोध लेख में हो, उस गलती को स्वीकार करना, ये भी महत्व है, ठीक है ना। ये सभी जो है नैतिकता में जो है आती है। इसके
सभी को फिर धन्यवाद। और कोई प्रश्न होगा पूछ सकते हैं, कोई आपकी जिज्ञासा हो। जी, एक प्रश्न है, जैसे कि हमने कोई शोध पत्र या फिर ऐसे शोध लेख किसी पब्लिकेशन में छपने के लिए दिया, हाँ और वहाँ पे विलंब के कारण वो हमारा शोध पत्र छपा नहीं, हाँ और हमने उनको दिया है, हाँ 2 महीने 4 महीने हो गए वो छपा नहीं, हाँ किसी कारणवश उनके डिले के कारण, हाँ टेक्निकल जो भी हुआ, हाँ तो क्या हम वो शोध पत्र आप कहीं और छपने के लिए दे नहीं सकते हैं? और दे सकते हैं। उसमें आप ये करना है, पहले जो कर लीजिए, आपको इतने शोध प्रबंध ये करने के लिए आपने हमें हम भेजे थे, लेकिन आपके विलंब के कारण हम दूसरे जगह में इसको प्रकाशित कर रहे हैं करके एक सूचना उनको दे दें। ये आपका अति मूल्य, क्योंकि क्या होगा, उनको आप बाद में कोई वो इग्नोर नहीं कर सकता। आपको सूचना मिली थी, हमने जो है हमारे लिए एक मान लीजिए दूसरे पत्रिका है, तो अब 2 महीने में प्रकाशित हो रहा है करके आप उनको शोध लेख समर्पण किया, 2 महीने में प्रकाशित नहीं हुई है, आप क्या कर सकते हैं उसमें, 6 महीने के बाद प्रकाशित किया। फिर 2 महीने के बाद आपने आपको ये सूचना दे रहे हैं हम, ये आप शोध लेख हम दूसरे स्थान पर हम शोध प्रकाशन के लिए, शोध लेख प्रकाशन करने के लिए दे रहे हैं करके एक सूचना दीजिए। इससे क्या होगा, कोई दिक्कत नहीं है आपको। हाँ हाँ नमस्ते। हाँ पुनरावृत्ति एवं कृतचौर्योः को वेदाति तर्हि अहं यदि कस्यापि विदुषा शोधलेखम् अनुगृह्णामि तत्र पुनरावृत्तिः जाता एवं च चौर्यमपि मया पुनरावृत्ति इत्यस्य तात्पर्यं किं, तस्यैव पुनः पुनः पुनरावृत्तिरिति शोध अन्ये विदुषा अपि मया पुनरावृत्तिः कृता। हाँ न पुनरावृत्तिरित्युक्ते भवद्भिरेव कश्चन विषयः स्वीकृतः इति चिन्तयतु। मदीयः एक एव लेखः, इदानीं भवता कश्चन लेखः लिखितः, स एव लेखः पुनः पुनः प्रकाश्यते। इदानीम् अस्मिन् वर्षे प्रकाशितः अयं शोधलेखः प्रकाशितः, वर्षद्वयानन्तरं पुनः स च एव श्लोकः, स एव शोधलेखः पुनः प्रकाश्यते चेत् पुनरावृत्तिः जाता। कृतिचौर्यं कदा भवति चेत् अन्येन विदुषा यश्च शोधलेखः लिखितः अथवा शोधप्रबन्धः लिखितः सः साक्षात् स एव विषयः भवता स्वीकृतः, तद् कृतिचौर्यम् इति उच्यते। तेन इदानीं सहायता, तत्रापि सहायता भवितुमर्हति, तं पृष्ट्वा तं अथवा तं विद्वांसं पृष्ट्वा मया एते विषयाः स्वीक्रियन्ते, एते विषयाः इति पृष्ट्वा तस्य सूचनाम् अथवा तस्य अनुमतिं प्राप्य यदि लिखति चेत् तस्य दोषः नास्ति, तदेव कृतिचौर्यं भवति। पुनरावृत्ति भवता यः शोधलेखः लिखितः तद् पुनः पुनः प्रकाशनं क्रियते चेत् पुनरावृत्तिरिति उच्यते। अयं भेदः खलु। इदानीं भवता कश्चन शोधलेखः सम्यक्तया लिखितः, अस्मिन् वर्षे कस्मिन् अथवा शोध पत्रिकायां कस्याञ्चित् शोधपत्रिकायां प्रकाशिता, वर्षद्वयात् पुनः स एव शोधलेखः तदेव शीर्षकयुतं त्वया एव यदि क्रियते चेत् पुनरावृत्तिर्जाता खलु। पुनरावृत्तिर्मध्ये अयं भेदः न, सामान्य मुख्यतया अयं भेदः वर्तते। पुनरावृत्ति मुख्यतया अत्र शोधनैतिकतायाम् इदं विषयद्वयमेव मुख्यतया भवति। कृतिचौर्यं किम् उच्यते चेत् 90% कृतिचौर्यम् अधिकं भवति, पुनरावृत्तिः स्वल्पमेव जायते। न क्वचित् किम् उच्यते चेत् इदानीं तदेव मया क्वचित् किम् अध्यात्मरामायणे क्वचित् आयाति इति मन्ये, मयापि द्रष्टव्यम्। रामायणस्य बहुविध अध्यात्मरामायणं बहूनि उपलभ्यन्ते, तत्र क्वचित् किम् उच्यते चेत् संयोजितम् इति स च श्लोकः मूलरामायणे कुत्रापि नास्ति, मया अवलोकितः। अतः अहं धैर्येण वच्मि, मूलरामायणे अयं श्लोकः कुत्रापि नोपलभ्यते। हाँ आप हिंदी में पूछ लीजिए, कोई दिक्कत नहीं। हाँ किंचित् विद्यार्थिना यद् शोधकार्ये स्वानुभवेन यद् विलिखितं वर्तते तस्य सन्दर्भः न दातुं शक्यते, परञ्च ये मौलिकग्रन्थाः सन्ति तत्र तु सन्दर्भाः न प्रदर्शिताः सन्ति,
तद् तु वेदेव विलिखितं यद् ऋषिणा कविना अवश्यम् तत् कथम् अनुसरणीयम् न न इदानीं तत्रैव मौलिकतायाः द्वैविध्यं वर्तते स्वकीयः विषयश्चेत् भवता एव विषयः वर्तते चेत् तस्य पुनः अनुभवेन यश्च लिखितः भवतः अनुभवे अथवा अन्येषाम् अनुभवे प्रश्नः भवितुमर्हति मया अनुभूतः अनुभवः किमर्थम् एतादृश अनुभवः अनुभूतः तस्य लेखने दोषः नास्ति यत्र भवद्भिः उल्लेखः क्रियते खलु तेन अयं विषयः उल्लिखितः यद् विषयं यथा स्वतन्त्रतया अन्वेषणं क्रियते तत्तु स्वां भवेत् अवश्यम् अवश्यं तत्र तु दोषः एव नास्ति तत्र भवतः एव तत्र किम् इति चेत् दायित्वं तद् भवतः स्वातन्त्र्यं वर्तते यदि अन्येन यश्च विषयः स्वीक्रियते अन्येन उक्तम् इदानीं महात्मा गान्धिना उक्तं सरदार वल्लभाई पटेल महोदयेन उक्तम् इति चेत् तदा तद् भवतः नास्ति खलु यतोहि भवतां वचने सत्यम् असत्यं वा इति चेत् भवता एव उच्यते इदानीम् अन्येन स्वीकृते विषये तत् सम्यक् अस्ति वा न वा इति भवता वक्तुं न शक्नोति खलु येन उक्तं तेन वक्तव्यं खलु भवतु अयमेव भेदः प्रश्न यथा भारतीय औद्योगिक संस्थाने अथवा IIT संस्थानानि यानि सन्ति तानि यत्किमपि शोधकार्यं चिकीर्षन्ति तस्य औट्कम् अपि अस्माभिः दरीदृश्यते समानमेव परञ्च अस्माकं क्षेत्रे केन प्रकारेण वयम् एतादृशान् शोधरोगान् चिकीर्षामः येषाम् औट्कम् वयमपि द्रष्टुं शक्नुमः तत्र मुख्यतया किमिति चेत् वयं संस्कृतक्षेत्रे अहं वदिष्यामि संस्कृतक्षेत्रे किं भवति चेत् अस्माकं शोधप्रबन्धः सर्वे शोधप्रबन्धाः सम्यक्तया न भवन्ति इति न अहं कदापि न वदिष्यामि अवश्यं शोध किन्तु आधुनिकसन्दर्भेण सह संयोजनीय अवगतो वा इदानीं कथम् इति चेत् युगानुगुणम् अस्माकं परिवर्तनम् अपेक्षितं समाजानुगुणं युगानुगुणम युग के साथ हम समाज के साथ आप देखिए मेरे पास एंड्रॉयड है मैं पुराना नोकिया को पकड़ के लेके जाता हूँ लेके जा सकते ऐसा नहीं है लेकिन आपके सभी के पास जो एंड्रॉयड होगा उसके कोई एप्लीकेशन होता है कोई व्हाट्सएप होता है आपको जो चाहिए आप क्या हो इग्नोरेंस हो जाता है नहीं है आपको फोन नहीं करेगा ऐसा नहीं है फोन सभी करते हैं लेकिन आपका जो है समाजोपयोगी जो है आपके युगान संदर्भानुगुण जो है आपका अस्तित्व नहीं हो पाएगा इसके लिए जो है आपके जो विषय जो ले लिया उसके आधुनिक परिप्रेक्ष्य में कैसे उसको हम दिखा सकते हैं आप जो न्याय विषय ले लिया वाद वहां पर होता है वाद का जो है विषय को आधुनिक कोर्ट में कैसे उसके साथ आप जोड़ना है अब जो कार्य कारण भाव है दंड से घट होता है करके पहला उदाहरण है आधुनिक कार्यकाल में कैसे उदाहरण को आप प्रोवाइड कर सकते हो अब अथवा उसको कैसे उसको दिखा सकते हो वो मेन है कार्य कारण भाव है ना दंड से घट दंडेन दंडः दंडः कारणं घटः कार्यः इति उच्यते न्यायशास्त्रे तत् पुरातनम् इदानीं केनचित् अपि आधुनिकेन दण्डोऽपि न दृश्यते घटोऽपि न दृश्यते कस्मिन् ग्रहे घटः वर्तते अधुना अस्ति वा तस्मिन् सन्दर्भे तस्मिन् युगे यतोहि ग्रह प्रतिग्रहं घटः भवति स्म प्रतिग्रहं दण्डः भवति स्म अवगतो तदनुगुणं भवद्भिः सच विषयः स एव किन्तु विषयस्य निरूपणं भवद्भिः आधुनिक अथवा युगानुगुणम् अस्माभिः अत्र विषयः प्रतिपादनीयः तदेव तत् इदानीम् अवश्यम् इदानीं मीमांसा दर्शनेषु न्यायानां सञ्चारः बहुत्र भवति बहवः न्यायाः वर्तन्ते अवगतो वा तत्र यथा पंगु
न्यायः पंगो इत्यादि बहवः अत्यधिक न्यायानां सञ्चारः मीमांसाशास्त्रे एव वर्तते। ततः भवद्भिः समाजोपयोगे स च न्यायः कुत्र इदानीम् अन्वयः भवितुमर्हति, कुत्र तस्य संयोजनं भवितुमर्हति इति यदि भवन्तः आधुनिकरीत्या यदि तस्य निरूपणं कुर्वन्ति चेत् अवश्यं समाजः स्वीकरोति। किमर्थं न स्वीकरोति समाजः? मया इदानीम् एकः संस्कृतभाषायां लेखः लिखितः। तदनन्तरम् एकवर्षानन्तरं सः लेखः तत्र गुजरातीभाषायां लिखितः। तर्हि पुनरावृत्तिदोषः वर्तते वा न? कुत्र? भवता एव लिखितः खलु, किन्तु विषयस्य निरूपणे पुनरावृत्ति तत्र भाषायाः भिन्नता, विषयस्य निरूपणस्य भिन्नता भवति। इदानीं भाषान्तरं चेत् तस्य विषयस्य किञ्चित् निरूपणस्य भिन्नता भवति, तत्र तु क्लेशः न भवति। छात्र या एकेडमिक लोग पढ़ते हैं और कुछ सामान्य पत्रिकाएं होती हैं जिनका शोध उपयोगिता नहीं होती पर समाज में वो चलती है। तो उस शोध विषय को जो शोध पत्र में दिया है उसके दूसरा लेख दूसरे से बन के ऐसी सामान्य पत्रिकाओं में देते हैं तो क्या ये कौन सा नहीं, उसका विषय निरूपण कैसे करते उसमें अवलंबित है। आपको सामान्य पत्रिका में देते हैं, सामान्य पत्रिका में भी दीजिए, कोई उसमें जो है आपको हिंदी पत्रिका होती है उसमें दीजिए, कोई इश्यू नहीं है, लेकिन वो निरूपण कैसे करती वो महत्व है। अब देखिए निरूपण का शैली दो तरीके के होते हैं। शोध पत्रिकाओं में जो निरूपण शैली अलग है, सामान्य जो पत्रिका होती है उसका निरूपण शैली अलग है। वो जो है अभी भाषाएं जो है बोलने की तरीका अलग होती है, हम घर में बोलने के तरीका अलग होते हैं, बोलते तो है, बोलचाली तो है ही है, लेकिन जो संभाषण है उसका अलग अलग है ना, उसी तरह। ठीक है, धन्यवाद। और किसी का कोई प्रश्न है? तो आप है ना, फिर बार बार अवसर मिलेगा भी नहीं। इस विषय पे बहुत कम विशेषज्ञ हैं जो आप लोगों को बता पाते हैं। पारदर्शिता इति वा? पारदर्शिता इत्यस्य तात्पर्यं भवता यश्च विषयः स्वीकृतः स च विषयः अन्येन न उल्लिखितः अथवा मया नूतनतया यः विषयः स्वीकृतः अस्मिन् ग्रन्थे अथवा अस्मिन् शास्त्रग्रन्थे एवं रीत्या निरूपितः इति स्पष्टतया उल्लेखः यत् क्रियते स च तस्य किमुच्यते चेत् पारदर्शिता इत्यस्य तात्पर्यम्। हाँ, मौलिकता, किन्तु पारदर्शी इदानीम् अन्येन लिखितमिति मया उक्तम् इति यदि निरूप्यते चेत् तत् पारदर्शिता कथं भवितुमर्हति? तदेव सम्बन्धः, मौलिकतायामेव अन्तर्भावः पारदर्शिता अपि भवति। मौलिकता यदा वर्तते भवतां शोधग्रन्थे वा अथवा शोधप्रबन्धे वा तदा पारदर्शिता स्वयम् आयाति। यदा मौलिकता नास्ति तदा पारदर्शिता अपि भवितुं न अर्हति, पारदर्शितां दर्शयितुमपि न शक्नोति। यथा इदानीं दर्पणे प्रतिबिम्बस्य मौलिकता अस्ति चेत् दर्पणे किम् उच्यते चेत् पारदर्शिता अपि भवितुम् अर्हति खलु। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्री गुरुवे नमः। आज दिनांक 18 फरवरी 2026 को आयोजित पांडुलिपि विज्ञान कार्यशाला के प्रथम सत्र में भाग लेने के लिए मैं शुभम शांडिल्य, शोधक छात्र हिंदू अध्ययन विभाग श्री लाल बहादुर शास्त्री विश्वविद्यालय, आप सभी सुधीजनों का हार्दिक अभिनंदन करता हूं। पांडुलिपि विज्ञान पर केंद्रित कार्यशाला के प्रथम सत्र में आज आप सभी की अत्यंत गरिमामयी उपस्थिति दर्ज हुई। यह इस सत्र का मुख्य प्रतिपाद्य
शोध प्रकाशन नैतिकता रहा, जिस विषय का प्रतिपादन व्याकरण शास्त्र के महनीय आचार्य प्रोफेसर मधुकेश्वर भट्ट जी द्वारा हुआ। सभा के संचालन के लिए हम प्रोफेसर विष्णुपद महापात्र जी महोदय के प्रति आभार प्रकट करते हैं और मुख्य उपवक्ता के रूप में उपस्थित प्रोफेसर मधुकेश्वर भट्ट महोदय के प्रति हम हृदय से कृतज्ञता ज्ञापित करते हैं। आपके सारगर्भित उद्बोधन ने शोध प्रकाशन से संबंधित नैतिक विषयों के विभिन्न आयामों को पुनः आलोकित किया है। आपके पांडित्यपूर्ण विश्लेषण ने इस कार्यशाला के स्तर को वैश्विक मानकों के अनुरूप प्रतिष्ठित किया है। मुख्य वक्ता के रूप में प्रोफेसर मधुकेश्वर भट्ट जी ने कहा है कि शोध सदैव चलता रहता है, जीवन में शोध की अतीव महत्ता है। उन्होंने वेदांत सूत्र के आदि सूत्र का अथातो ब्रह्म जिज्ञासा और व्याकरण सूत्र के आदि सूत्र अथ शब्दानुशासन का उल्लेख कर उसके माध्यम से ग्रंथ के आरंभ में कोई एक पद आता है तो उसका क्या अर्थ होता है, उसका प्रतिपादन करना शोध में प्रवेश करने के लिए उपयुक्त होता है। उन्होंने बताया कि शोध में मुख्यतया केवल ज्ञानार्जन ही उपयुक्त नहीं होता, बल्कि ज्ञानार्जन के साथ समाज में उसकी उपयोगिता भी अपेक्षित होती है। जो अधीत शोध होता है उसके परिणामों में यदि समाजोपयोग उपस्थित नहीं होता है तो उसमें सत्यता, सार्थकता, पारदर्शिता आदि नहीं होती है, उसका प्रयोजन भी सिद्ध नहीं होता है। शोध प्रकाशन में कैसी नैतिकता होनी चाहिए यह अपेक्षित होता है, इस बात पर उन्होंने बल दिया। उन्होंने कहा कि चैट जीपीटी आदि में शोध विषय से संबंधित प्रश्न डालने पर हमें कतिपय उत्तर प्राप्त होते हैं जिनको क्रॉस चेक करना, जिनका पुनरावलोकन करना आवश्यक होता है। शोध प्रबंध में दीर्घतया विषय का प्रतिपादन होता है और शोध लेख में दीर्घ विषयों को सारगर्भित करके प्रस्तुत करना एक शोधार्थी का कौशल होना चाहिए। उन्होंने शोध प्रकाशन में नैतिकता से संबंधित कुछ बिंदुओं का पर भी विचार किया, जैसे कि सत्यनिष्ठा, यानी कि किस अभिप्राय से शोध लेख या प्रबंध लिखा जाता है। विषय में आवागमन हेतु सत्यनिष्ठा आवश्यक होती है। मौलिकता के बारे में उन्होंने चर्चा की कि विषय की मूल युक्तता किस प्रकार की होती है। विषय चयन में मौलिकता की बात उन्होंने की। कृतिचौर्य की बात की, कृतिचौर्य में मौलिकता का हनन होता है, इस पर भी उन्होंने बल दिया। पारदर्शिता पर बात की कि शोध प्रबंध में क्रम, प्रकार आदि के माध्यम से स्पष्ट उल्लेख उनका अपेक्षित होता है। मौलिकता के न होने से पारदर्शिता भी नहीं होती है। संदर्भों को एक उपयुक्त शोध प्रबंध में स्थान मिलना चाहिए, इसकी भी बात की। फर्स्ट सोर्स क्या होता है, सेकंड सोर्स क्या होता है, इसकी भी बात चर्चा हुई। अन्य ग्रंथों के विषयों की जो सहायता ली जाती है उस पर भी बात की गई कि दो या दो से अधिक ग्रंथों के विषयों का परस्पर संबंध विवेचित करना एक उचित शोध प्रबंध में उपयुक्त होता है। ऑथरशिप एथिक्स भी शोध प्रबंध में उचित होता है कि अन्य लेखक के विषयों का विवेचन शोध प्रबंध में सूक्ष्म रूप से विवेचित होना चाहिए। डुप्लीकेट पब्लिकेशन यानी कि पुनरावृत्ति का भी उन्होंने उल्लेख किया कि यह वर्जित है। और कार्यशाला की सार्थकता इसमें उपस्थित उत्साही प्रतिभागियों से भी होती है। विभिन्न विभागों से आए हुए शोधार्थियों ने, जिसमें कि नवीन बैच के, अद्यतन बैच के भी शोधार्थी शामिल हैं, तो उन्होंने न केवल अनुशासित रहकर के व्याख्यान को धैर्यपूर्वक सुना, बल्कि प्रश्नोत्तर सत्र के दौरान अपनी जिज्ञासाओं से चर्चा को एक वैचारिक गहराई प्रदान की। इस सत्र के माध्यम से हमने पांडुलिपि विज्ञान के क्षेत्र में एक ठोस आधारशिला रखी है। साहित्य और इतिहास की विरासत को सहेजना केवल एक कार्य नहीं, बल्कि आने वाली पीढ़ियों के प्रति हमारा उत्तरदायित्व है। अंत में मैं उन सभी प्रत्यक्ष और अप्रत्यक्ष सहयोगियों को धन्यवाद देता हूं
जिन्होंने इस सत्र के प्रबंधन और आयोजन को निर्बाध बनाने में अपना बहुमूल्य योगदान दिया है। धन्यवाद।